गुरुगुहाय भक्तानुग्रहाय कुमाराय नमो नमस्ते। गुरुगुहाय भक्तानुग्रहाय गुणातीताय रूपरहिताय हरिहरविरिञ्चिरूपाय सच्चिदानन्दस्वरूपाय शिवाय गुरुगुहाय भक्तानुग्रहाय कुमाराय नमो नमस्ते। सकलागममन्त्रसारज्ञाय सत्सम्प्रदाय सर्वज्ञाय सकलनिष्कळप्रकाशकाय सामरस्य सम्प्रदायकाय विकलेवरकैवल्यदानाय विकल्पहीनाय विज्ञानाय शुकवामदेववन्दितपदाय शुकवामदेव मुक्तिभेद।